पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयम् व्यासेन ग्रथितां पुराणमुनिनां मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनी अम्ब त्वामनुसन्दधामि भगवद्गीते भवद्वेषिणीं नमोऽस्तु ते व्यासविशालबुद्धे तपत्रनेत्रा येन त्वया भारततैलपूर्णः प्रज्वालितो ज्ञानमयप्रदीपः కరోతి పంగుం ృపా వందే పరమానందమాధవం జయ శ్రీరామ్మండి ఇప్పుడు మనం భగవద్గీత మూడవ అధ్యాయం కర్మయోగంలోని నాలుగవ శ్లోకాన్ని నేర్చుకుందాం ఇప్పుడు ఈ శ్లోకాన్ని చిన్న చిన్న పదాలుగా చేసి నేను రెండుసార్లు చెప్తానండి మొదటిసారి మీరు విని రెండవసారి నాతో పాటు చెప్పండి నర్మణ ననారంభాత్ మనారంభాత్ నైష్కర్మ్యం నైష్కర్మ్యం పురుషోస్నుతే पुरुषोस्नुते नचा नचा सन्यासा सन्यासा नादेवा नादेवा ना देवा, ना देवा सिद्धिम सिद्धिम समाधि समाधि गच्छति गच्छति इकड़ा ం అనారంభాత్ కర్మణం అనారంభాత్ కలిపితే కర్మణనారంభాత్ ఇక్కడ పురుష అశ్ను అశ్ను పురుషోస్ను ఇది సన్యసనాదేవ కలిపి చెప్పేయాలండి ఇప్పుడు మళ్ళీ న मनरम्भात् मनारम्भात् नैष्कर्म्यं नैष्कर्म्यं पुरुषोऽस्नुते पुरुषोऽस्नुते न च न च सन्यस सन्यस नादेवा नादेवा సిద్ధిం సిద్ధిం సమధి సమధి గచ్చతి గచ్చతి ఇప్పుడు ఈ శ్లోకాన్ని ఒక్కొక్క లైను నేను రెండు సార్లు చెప్తానండి అది కూడా మొదటిసారి మీరు విని రెండవసారి నాతో పాటు చెప్పండి నర్మణామనారంభాత్ न मनारम्भात् नैष्कर्म्यं ना पुरुषोऽस्नुते नैष्कर्म्यं पुरुषोऽस्नुते न च सन्यसनादेवा न च सन्यसनादेवा सिद्धिं समधिगच्छति सिद्धिं समधिगच्छति इडु मळि न कर्मणामनारम्भात् न कर्मणामनारम्भात् नैष्कर्म्यं पुरुषोऽस्नुते नैष्कर्म्यं पुरुषोऽस्नुते न च सन्यसनादेवा సిద్ధిం సమధిగచ్చతి సిద్ధిం సమధిగచ్చతి ఇప్పుడు ఈ శ్లోకాన్ని నేను ఇరవై ఒక్కసార్లు చెప్తానండి మీరు కూడా నాతో పాటు చెప్పండి నర్మణామనారంభాత్ నైష్కర్మ్యం పురుషోస్ను न च सिद्धिं समधिगच्छति न कर्मणामनारम्भात् नैष्कर्म्यं पुरुषोस्नुते न च सिद्धिं समधिगच्छति न कर्मणामनारम्भात् नैष्कर्म्यं पुरुषोऽस्नुते न च सन्न्यसनादेवा सिद्धिं समधिगच्छति न कर्मणामनारम्भात् नैष्कर्म्यं पुरुषोऽस्नुते न च सन्यसनादेव सिद्धिं समधिगच्छति न मनारम्भात् नैष्कर्म्यं पुरुषोस्नुते न च सन्न्यसनादेव सिद्धिं समधिगच्छति न कर्मणामनारम्भात् नैष्कर्म्यं पुरुषोऽस्नुते न च सिद्धिं समधिगच्छति न कर्मणामनारम्भात् नैष्कर्म्यं पुरुषोऽस्नुते न च सिद्धिं समधिगच्छति न कर्मणामनारम्भात् नैष्कर्म्यं पुरुषोस्नुते न, न च सिद्धिं समधिगच्छति न कर्मणामनारम्भात् नैष्कर्म्यं पुरुषोऽस्नुते न च सन्न्यसनादेवा सिद्धिं समधिगच्छति न कर्मणामनारम्भात् नैष्कर्म्यं पुरुषोऽस्नुते न च सन्यसनादेव सिद्धिं समधिगच्छति न मनारम्भात् नैष्कर्म्यं पुरुषोस्नुते न च सिद्धिं समधिगच्छति न मनारम्भात् नैष्कर्म्यं पुरुषोऽस्नुते न च सन्न्यसनादेवा सिद्धिं समधिगच्छति न कर्मणामनारम्भात् नैष्कर्म्यं पुरुषोऽस्नुते न च सन्न्यसनादेवासिद्धिं समधिगच्छति न कर्मणामनारम्भात् नैष्कर्म्यं पुरुषोऽस्नुते न च सन्न्यसनादेवा सिद्धिं समधिगच्छति न कर्मणामनारम्भात् नैष्कर्म्यं पुरुषोऽस्नुते न च सिद्धिं समधिगच्छति न कर्मणामनारम्भात् नैष्कर्म्यं पुरुषोऽस्नुते न च सन्न्यसनादेवासिद्धिं समधिगच्छति न, न कर्मणामनारम्भात् नैष्कर्म्यं पुरुषोऽस्नुते न च सन्यसनादेवा सिद्धिं समधिगच्छति न कर्मणामनारम्भात् नैष्कर्म्यं पुरुषोस्नुते न च सिद्धिं समधिगच्छति न कर्मणामनारम्भात् नैष्कर्म्यं पुरुषोऽस्नुते न च सन्न्यसनादेव सिद्धिं समधिगच्छति न कर्मणामनारम्भात् नैष्कर्म्यं पुरुषोऽस्नुते न च सन्न्यसनादेवा सिद्धिं समधिगच्छति ంభాత్ నైష్కర్మ్యం పురుషోస్ను సన్యసనా సిద్ధిం సమధిగచ్చతి ఇప్పటి వరకు మనం భగవద్గీత మూడవ అధ్యాయం కర్మయోగంలోని నాలుగవ శ్లోకాన్ని నేర్చుకున్నాం తిరిగి ఐదవ శ్లోకంతో మళ్ళీ కలుద్దాం ఈ భగవద్గీత తెలుగు ఛానల్ని ఇప్పటి వరకు సబ్స్క్రైబ్ చేసుకొని వారు సబ్స్క్రైబ్ చేసుకోండి ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి షేర్ చేయండి కామెంట్ చేయండి జై శ్రీరామ్